श्रीसरस्वती द्वादशनामस्तोत्रम् सरस्वतीद्वयं दृष्ट्वा वीणा पुस्तकधारिणी हंसवाहा समायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पञ्चमं जगति ख्यातं षष्ठं वागीश्वरी तदा कौमारी सप्तमं प्रोक्ता अष्टमं ब्रह्मचारिणी नवमं बुद्धिधात्री च दशमं तु वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्रह्मी द्वादशनामानि त्रिसञ्ज्ञायपटे नरः सर्वसिद्धिकरं तस्या प्रसन्ना परमेश्वरी समे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती